प्रभात मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भूतीनां च संस्कृतवार्ताः श्रोतुं सम्प्रति वार्ताः देहली मुख्यमन्त्रिणे उच्च न्यायालयेन मध्यांतर प्रतिभूत नवदेहली प्रस्तुते प्रचलिष्यमाणायां लोकसभा निर्वाचने प्रचाराय देहली मुख्यमन्त्रिणे अरविंद केजरीवाल वर्याय उच्च न्यायालयः शुक्रवासरे जून प्रथम दिनाङ्कपर्यन्तं मध्यांतर प्रतिभूत्वं प्रादात्। देहली मद्यपान विभाग नीति कोलाहलिक निर्देशनालयेन अरविंद केजरीवालः बन्धनम् अनुभूतवान्। अंतिमतया प्रतिभूत्वं प्राप्य केजरीवालः लोकसभा निर्वाचनस्य प्रचारे भागं ग्रहीतुम् अवकाशं प्राप्नोत्। भाजपक्षस्य प्रशासने चैतन्यं नवदेहली सर्वकारीय स्वायत्त संस्थाः कांग्रेस सर्वकारः निर्लक्ष्यं कृतवान्। अस्माकं भारतीय जनता पक्षस्य प्रशासने ताः चैतन्यं प्राप्नुवन् इति केन्द्र वित्त सचिवा निर्मला सीतारमण असूचयत्। भारतीय जनता पक्षस्य प्रशासने सर्वकारीय स्वायत्त संस्थाः अधोगतिं प्राप्नुवन् इति राहुल गांधी आरोपं कृतवान्। तस्मै उत्तरं निर्मला सीतारमण प्रादात्। सर्वकारीय स्वायत्त संस्थां हिंदुस्तान एरोनॉटिक लिमिटेड संयोज्य नैकाः संस्थाः कांग्रेस निर्लक्ष्यम् अकरोत्। परं मोदे अधिकारे ताः सर्वाः चेतनां प्राप्नुवन्। चतुर्षु वर्षेषु HAL संस्थायाः विपणि मौल्यं 13% पर्यन्तं वृद्धिं गतम्। तत्रापि 2.5 लक्ष कोटि 2.5 लक्ष कोटि पर्यन्तम् अभिवर्धितं। 23-24 वर्षतमे अधिक आर्थिक वर्षे HAL मार्केट 29,810 इति कोट्यधिकम् आयं प्राप्नोत् इति असूचयत्। श्रोतारः अग्रे सरामः। स्वहत्या नैव कार्या प्रौढशाला परीक्षाणां फलितानि प्रकटितानि। केचित् अत्यधिकान् अंकान् प्राप्य उत्तीर्णाः तेभ्यः सुधर्माभिनन्दनम् अर्पयते। तादृशानां श्रेष्ठानां विद्यार्थिनां मातरः पितरः अध्यापकाश्च अभिवन्द्यन्ते। किन्तु केचन छात्राः उत्तीर्णाः भूत्वा वैफल्यं च अनुभवन्ति। तादृशैः नैराश्यं नालम्बनीयम्। पुनः प्रयत्नेन साफल्यम् आप्तुं शक्यम्। मद्दुरु प्रदेशे लिखितानां धेयो विद्यार्थी अनुत्तीर्णः स्वहत्याम् अकरोत् इति दारुणा वार्ता श्रुता। एवं अमृता नाम्नी विद्यार्थिनी उत्तीर्णापि अधिका अंका न प्राप्ता इति हेतोः प्राणान् अत्यजत् इति श्रूयते। एतत् अतीव अनुचितम्। परीक्षासु अत्यल्पान् अंकान् प्राप्तवन्तोपि जीवने साफल्यं लब्धवन्तः सन्ति बहवः। शाला विद्या प्राप्तव्या किन्तु जीवन विद्या ततोऽधिका। अतः स्वहत्या प्रवृत्तिः खण्डनीया। अन्येपि केचन क्षुल्लकैः कारणैः स्वहत्यां कुर्वन्ति इति दुःखदो विषयः। केषुचित् क्षणेषु दुर्बलं मनः स्वहत्या एव श्रेयसी इति वदति। किन्तु जगति दुःखिनो बहवः सन्ति। तद् अपेक्षया वयमेव भाग्यवन्तः इति सन्तोष्टव्यम्। स्वहत्यया परहत्यया वा कापि समस्या परिहृता न भवति। परीक्षा काले स्वपुत्राः मातापितृभ्यां संरक्षणीयाः धैर्यदानेन। श्रोतारः अग्रे सरामः। गण्येभ्यः पद्मश्री प्रदानं राष्ट्रपतिना नवदेहली 24-द्विसहस्रतम वर्षस्य पद्म प्रशस्तेः राष्ट्रपतेः द्रौपदी मुर्मू वर्या गुरुवासरे राष्ट्रपति भवने प्रादात्। कला क्षेत्रे अनुपमा होश्केरे, साहित्य क्षेत्रे श्रीधर मक्कम कृष्णमूर्ते, KS राजण्णा सोमस्य, समाजसेवायै उद्यम क्षेत्रे शशि सोनिश्च पद्मश्री प्रशस्त्या सभाजिताः। नटः चिरंजीवी नटी वैजयन्तिमाला सर्वोच्च न्यायालयस्य आद्या न्यायाधीशा दी फातिमा बीवी बॉम्बे समाचार पत्रिकायाः मुख्य
मुर्मुजी एन कामा भारतीय जनता पक्षस्य ज्येष्ठ नायकः ओ राजगोपालः तमिलुनटः दि विजयकान्तश्च पद्म प्रशस्त्या विभूषिताः अस्मिन् वर्षे आहत्य 32 साधकेभ्यः पद्म प्रशस्तिः केन्द्र सर्वकारेण प्रदायि। श्रोतारः अग्रेसर हिंदू संख्यायां 7.8% ह्रासः नवदेहली भारत राष्ट्रस्य धर्माधारितां जनसंख्यां प्रति प्रधानमन्त्रिणो आर्थिक सूचना समित्या कृताध्ययनस्य अंकसंख्या प्रकटिता। तदनुगुणं भारते देशे बहुसंख्यकानां गतेषु 65 वर्षेषु 7.8% प्रमाणे अवनतिं प्राप्नोत् एवं जैन पारसी जनेषु अपि संख्या न्यूना समजायत। अस्मिन्नेव समये अल्पसंख्यकानां प्रमाणं गणनीयरीत्या वर्धत। 50-90 ततः पुनः 15-2 इति वर्षेषु भारते मुस्लिम संख्यायां 43.15% वृद्धिः चेत् क्रैस्तानां 5.38%, सिख समुदायस्य संख्यायां 6.58% पर्यन्तं वृद्धिः अभवत्। बौद्धानां संख्या तु अल्पप्रमाणे वर्धिता इति 65 वर्षाणाम् अध्ययनस्य वृत्तम् असूचयत्। विश्वस्य 67 देशेषु एतत् अध्ययनं कृतं। मुस्लिम संख्या बाहुल्येषु पार्श्वदेशेषु मुस्लिम संख्या वृद्धिः अभवत्। बांग्लादेशे मुस्लिम संख्या 18.5% वृद्धिं गता चेत् पाकिस्ताने 3.75%, अफगानिस्ताने 0.9% वृद्धिः अभवत्। म्यांमार देशे थेरवाड बौद्धानां जनसंख्या 65 वर्षेषु 10% न्यूना जाता। मालदीव समुदाये शफी सुन्नी जनसंख्या 1.74 प्रमाणे कुंठिता। पार्श्वनीनोः भूतान लंकादेशयो बौद्ध धर्मीयाणां जनसंख्या क्रमशः 17% 5% इति पर्यन्तं न्यूना अभवत्। हिन्दुराष्ट्रम् इति कथ्यमाने नेपालदेशे हिन्दूनां संख्या 3.6% पर्यन्तम् अवनतिं प्राप्नोत्। श्रोतारः अग्रेसरामः। परमाणु स्फोटकाक्रमणं करिष्यते मास्को। उक्रेन देशाय अमेरिकनेत्रिकानां न्याटो देशानां सहकारो अग्रे प्रवर्तित इति आक्रोशं रष्या देशः व्यक्तीकृत्य न्याटो उक्रेन प्रति स्वसेनां प्रेषयिष्यति चेत् परिस्थितिः गभीरा भविष्यति। तदास्माभिः न्याटो राष्ट्रयोः ब्रिटेन राजधान्यां लंडन नगर्यां फ्रांस राजधान्यां प्यारिस पुर्यां परमाणु स्फोटकाक्रमणं करिष्यते इति जागरां प्रादात्। एतद्विषये प्रतिक्रियां ददत रष्या देशस्य प्राक्तनाध्यक्षः पुटिनस्य आप्तः डिमित्री मेदवेदेव। केचन पाश्चात्य देशाः उक्रेन प्रति सैन्यानि प्रेषयन्तः सन्ति। न्याटो दलानि साक्षात् युद्धे निरतानि। रष्या एतस्य विरुद्धं प्रतिक्रियां करिष्यति, परन्तु उक्रेन सीम्नि नेति वदन् न्याटो राष्ट्रेभ्यः जागरां प्रादात्। सद्यः काले अमेरिका, ब्रिटेन, फ्रांस, पोलैंड, बाल्टिक देशाश्च उक्रेन प्रति स्वसैन्य योद्धानां प्रेषण विषयम् अवदन्। श्रोतारः अग्रे सरामः। भारते अस्थिरतायै अमेरिका यत्नः मास्को। अमेरिका देशः भारत राष्ट्रं संयोज्य नैकदेशेषु अस्थिरतां स्रष्टुं प्रयतमानोऽस्ति। भारतेन साहान्य राष्ट्राणां विषये चञ्चुप्रवेशं कृत्वा शान्तिम् अमेरिका नाशयन् अस्ति इति रष्या देशः आक्षेपः। खलिस्तानी उग्रस्य गुरुपत्वन्त सिंहस्य हत्यातन्त्रविषयेपि अमेरिका योग्यं साक्ष्यम् अदत्त्वा गंभीरतया आरोपं कुर्वन् अस्ति इति रष्या देशः आरोपणम् अकरोत्। गुरुपत्वन्त सिंहस्य हत्यायाः भूमिकायां भारतः हस्तः अस्ति इति वाशिंग्टन पोस्ट प्रतिभासमाना
विदेशांग वक्त्री मरिया झक्रोवा अमेरिका देश एतावत् पर्यन्तं योग्यं साक्ष्यं नादात् इत्यवदत्। श्रोतारः अग्रे सरामः। षट् नक्सलैः शरणागतेः सुकमा छत्तीसगढ़ 37 इति रूप्यकं 37 लक्षं बहुमानपत्राणि। षट् नक्सलाः छत्तीसगढ़ प्रान्तस्य सुकमा मण्डलस्य आरक्षकालयम् आगत्य शरणागताः। एतेषां सूचनाप्रदातृभ्यः छत्तीसगढ़ राज्य सर्वकारः बृहत् प्रमाणे बहुमान प्रदानम् अघोषयत्। एतन्मध्ये एव एते षट् नक्सलाः गुरुवासरे स्वयम् आगत्य शरणं प्रपन्नाः। अस्मिन् वर्षे भद्रता दलीयाः छत्तीसगढ़ प्रान्ते 91 नक्सलान् अमारयन्। एतत् सन्दर्भे एव अधिकसंख्यायां शरणम् आगच्छन्तः सन्ति। एतेभ्यः समुचिताश्रयादि व्यवस्थां कृत्वा सर्वकारः रक्षति। अग्रे पश्यामः। भारतस्य व्यङ्ग्यं बेंगलुरु पुरातन वैदिक साहित्याय संस्कृत साहित्य ज्ञानाय यूपीएससी सार्वजनिकाधिकारी स्पर्धा परीक्षायाम् अवकाशो नास्ति, परम इस्लामिक अध्ययनं संयोजितं परिणामरूपेण उर्दू स्वीकर्तारौ अधिका मुस्लिम अभ्यर्थिनो IAS स्थानेभ्यः चिताः भवन्ति। यतो हि उर्दू परीक्षायाः लेखकाः मुस्लिम अभ्यर्थिन एव, परं हिन्दुभ्यः एतद् विषये लक्ष्यमेव नास्ति। जिहादी इस्लाम विषयः शीघ्रं निष्कासनीयः, जिहादी इस्लाम विषयः शीघ्रं निष्कासनीयः इति सर्वे हिन्दवः भारत प्रधानिनं विज्ञापनं कुर्युः, नो चेत् हिन्दुरपि न भवति, हिंदू धर्मोपि हिंदू राष्ट्रे न भवति इति केचन यूपीएससी अभ्यर्थिनो प्रधानिनम् असूचयत्। श्रोतारः अग्रे सरामः। बाहुबली विमोचनाय सिद्ध। भारते पुरातन कालस्य चित्र चालित निर्माणाय तेषाम् उत्साह समर्पणा एव स्फूर्तिः इति चित्र निर्देशक राजमौलिः अवदत्। सर्वभाषासु मे 17 दिनांके डिस्ने हॉटस्टार मध्ये प्रसारः भविष्यति। श्रोतारः डिस्नी प्लस इति हॉटस्टार मध्ये प्रसारः भविष्यति। अग्रे सरामः। आंजनेयस्य भागित्वे ₹1,00,000 दण्डनं नवदेहली। मुकुंद मुरारी चलचित्रे इव कश्चन भुव्याजे देवमेव भागिनं कृत्वा प्रकरणम् अवस्थापयत्। भुव्याज्ययुते स्थले आंजनेयस्य आलयः अस्ति इति कारणेन आंजनेयम् एव सहभागिनं कृत्वा प्रतिवादिनो भूक्रयणं न कुर्युः तथा निर्बन्धो विधीयताम् इति न्यायालयाय आवेदनं समार्पयत्। परं न्यायाधीशः एतत्तु केवलं भूवगिलनार्थं कृतं प्रकरणम्, अत्र आञ्जनेयः कुतो समानीतः इति पृष्ट्वा आवेदनकर्त्री ₹1,00,000 दण्डनं ददात्। श्रोतारः अद्यतनीयवार्ताः अत्रैव समापयामः। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतम्। नमो नमः।